श्रीजगदम्बायै नमः। पञ्चमस्कन्धः प्रथमोऽध्यायः। ऋषय ऊचुः भवता कथितं सूत महदाख्यानमुत्तमं कृष्णस्य चरितं दिव्यं सर्वपातकनाशनं सन्देहो अत्र महाभाग वासुदेवकथानके जायते नः प्रोच्यमाने विस्तरेण महामते वने गत्वा तप्तं वासुदेवेन दुष्करं विष्णोः अंश अवतारेण शिवस्य आराधनं कृतं वरप्रदानं देव्या च पार्वत्या यत्कृतं पुनः जगन्मातुश्च पूर्णायाः श्रीदेव्याः अंशभूतया ईश्वरेण अपि कृष्णेन कृतः तौ सम्प्रपूजितौ न्यूनता वा किम् अस्ति अस्य तदेवं संशयो मम। सूत उवाच शृणुध्वं कारणं तत्र मया व्यासश्रुतं च यत् प्रब्रवीमि महाभागाः कथां कृष्णगुणान्वितां वृत्तान्तं व्यासतः श्रुत्वा वैराटी सुतजः तदा पुनः पप्रच्छ मेधावी सन्देहं परमं गतः। जनमेजय उवाच सम्यक् सत्यवती सूनो श्रुतं परमकारणं तथापि मनसः वृत्तिः संशयं न विमुञ्चति। कृष्णेन आराधितः शम्भोः तपस्तप्त्वा अतिदारुणं विस्मयो अयं महाभागः देवदेवेन विष्णुना यः सर्वात्मा अपि सर्वेशः सर्वसिद्धिप्रदः प्रभुः स कथं कृतवान् घोरं तपः प्राकृतवद् हरिः जगत्कर्तुं क्षमः कृष्णः तथा पालयितुं क्षमः संहर्तुम् अपि कस्मात् सः दारुणं तप आचरत्। व्यास उवाच सत्यमुक्तं त्वया राजन् वासुदेवः जनार्दनः क्षमः सर्वेषु कार्येषु देवानां दैत्यसूदनः तथापि मानुषं देहमाश्रितः परमेश्वरः कृतवान् मानुषान् भावान् वर्णाश्रम समाश्रितान् वृद्धानां पूजनं चैव गुरुपाद अभिवन्दनं ब्राह्मणानां तथा सेवा देवता आराधनं तथा शोके शोकाभियोगश्च हर्षे हर्षसमुन्नतिः दैन्यं नाना अपवादाश्च स्त्रीषु काम उपसेवनं कामः क्रोधः तथा लोभः काले काले भवन्ति तथा गुणमये देहे निर्गुणत्वं कथं भवेत्। सौबली शापजात् दोषाः तथा ब्राह्मणशापजात् निधनं यादवानां तु कृष्णदेहस्य मोचनं हरणं लुण्ठनं तद्वत् तत्पत्नीनां नराधिप अर्जुनस्य अस्त्रमोक्षे च क्लीबत्वं तस्करेषु च अज्ञत्वं हरणे गेहात् प्रद्युम्न अनिरुद्धयोः एवं मानुषदेहे अस्मिन् मानुषं खलु चेष्टितं विष्णोः अंशावतारे अस्मिन् नारायणमुनेः तथा अंशजे वासुदेवे अत्र किं चित्रं शिवसेवने स हि सर्वेश्वरः देवः विष्णोः अपि च कारणं सुषुप्तस्थाननाथः स विष्णुना च प्रपूजितः तद् अंशभूताः कृष्णाद्याः तैः कथं न स पूज्यते। अकारः भगवान् ब्रह्मापि उकारः स्यात् हरिः स्वयं मकारः भगवान् रुद्रः अपि अधर्ममात्रा महेश्वरी अर्धमात्रा महेश्वरी उत्तरोत्तरभावेन अपि उत्तमत्वं स्मृतं बुधैः अतः सर्वेषु शास्त्रेषु देवी सर्वोत्तमा स्मृता अर्धमात्रा स्थिता नित्या यान् उच्चार्य विशेषतः विष्णोः अपि अधिकः रुद्रः विष्णुस्तु ब्रह्मणो अधिकः तस्मात् न संशयः कार्यः कृष्णेन शिवपूजने इच्छया ब्रह्मणः वक्त्रात् वरदानार्थम् उद्भवौ मूलरुद्रस्य शम्भूतः रुद्रनामा द्वितीयकः सोऽपि पूज्यः अस्ति सर्वेषां मूलरुद्रस्य काकता देवी तत्त्वस्य सान्निध्यात् उत्तमत्वं स्मृतं शिवे अवतारा हरेः एवं प्रभवन्ति युगे युगे योगमाया प्रभावेण न अत्र कार्याविचारणा या नेत्रपक्ष्म परिसञ्चलनेन सम्यक् विश्वं सृजति अवति हन्ति निगूढभावा सा येषा करोति सततं द्रुहिणाच्युत ईशान् नानावतारकलने परिभूयमानान् सूतिगृहात् व्रजनमपि अनया नियुक्तं सङ्गोपितश्च भवने पशुपालराज्ञः सम्प्रापितश्च मथुरां विनियोजितश्च श्रीद्वारकां
प्रणयने ननु भीतचित्तः निर्माय षोडशसाहस्रशत अर्धकाः ताः नार्यः अष्टसम्मततराः स्वकलासमुत्ताः तासां विलासवशगं तु विदाय कामं दासीकृतः हि भगवान् अनया अपि अनन्तः एकापि बन्धनविधौ युवती समर्था पुंसः यथा सुदृढलोहमयं तु धाम किं नाम षोडशसाहस्रशत अर्धकाः च तं स्वीकृतं शुकमिव अतिनिबन्धयन्ति सात्राजिति वशगतेन मुदान्वितेन प्राप्तं सुरेन्द्रभवनं हरिणा तदानीं कृत्वा मृदं मघवता विकृतः तरूणाम् ईशः प्रिया सदनभूषणतां यः आप यो भीमजां हि हृतवान् शिशुपालकादीन् जित्वा विधिं निखिलधर्मकृतः विदित्सु जग्राहतां निजबलेन च धर्मपत्नीं को असौ विधिः परकळत्रहृतौ विजातः अहङ्कारवशः प्राणी करोति च शुभाशुभं विमूढः मोहजालेन तत्कृतेन अतिपातिना अहङ्कारात् हि सञ्जातम् इदं स्थावरजङ्गमं मूलात् हरिहरादीनाम् उग्रात् प्रकृतिसम्भवात् अहङ्कारपरित्यक्तः यदा भवति पद्मजः तदा विमुक्तः भवति नो चेत् संसारकर्मकृत् तन्मुक्तः तु विमुक्तो हि बद्धः तद्वशतां गतः स न नारी न धनं गेहं न पुत्रा न सहोदराः बन्धनं प्राणिनां राजन् अहङ्कारः तु बन्धकः अहं कर्ता मया च इदं कृतं कार्यं बलीयसा करिष्यामि करोमि एवं स्वयं भद्राति प्राणभृत् कारणेन विना कार्यं न सम्भवति कर्हिचित् यथा न दृश्यते जातः मृत्पिण्डेन विना घटः विष्णुपालयिता विश्वस्य अहङ्कार समन्वितः अन्यथा सर्वदा चिन्ता अम्बुदौ मग्नः कथं भवेत् अहङ्कारविमुक्तस्तु यदा भवति मानवः अवतारप्रवाहेषु कथं मज्जेत् शुभाशयः मोहमूलम् अहङ्कारः संसारः तत्समुद्भवः अहङ्कारविहीनानां न मोहो न च संसृतिः त्रिविधः पुरुषः प्रोक्तः सात्विकः राजसः तथा तामसस्तु महाराज ब्रह्मा विष्णु शिवादिषु त्रिविधः त्रिषु राजेन्द्र कः अज ईशादिषु सर्वदा अहङ्कारः सदा प्रोक्तः मुनिभिः तत्त्वदर्शिभिः अहङ्कारेण तेन एव बद्धाः एते न संशयः माया विमोहिताः मन्दाः प्रवदन्ति मनीषिणः करोति स्वचया विष्णुः अवतारान् अनेकशः मन्दः अपि दुःखगहने गर्भवासे अतिसङ्कटे न करोति मतिं विद्वान् कथं कुर्यात् स चक्रभृत् कौसल्या देवकी गर्भे विष्ठामलसमाकुले स्वेच्छया प्रवदन्ति अद्दागतः हि मधुसूदनः वैकुण्ठसदनं त्यक्त्वा गर्भवासे सुखं नु किं चिन्ताकोटिसमुत्थाने दुःखदे विषसंमिते तपस्तप्त्वा क्रतून् कृत्वा दत्त्वा दानानि अनेकशः न वाञ्छन्ति यतः लोकाः गर्भवासं सुदुःखदं स कथं भगवान् विष्णुः स्ववशः चेत् जनार्दनः गर्भवासरुचिः भूयात् भवेत् स्ववशता यदि जानीहि त्वं महाराज योगमायावशे जगत् ब्रह्मादिस्तम्भपर्यन्तं देवमानुषतिर्यगं मायातन्त्री निबद्धाः ये ब्रह्मा विष्णुहरादयः भ्रमन्ति बन्धम् आयान्ति लीलया च ऊर्णनाभवत् इति श्रीमद्भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे योगमाया प्रभावर्णनं नाम प्रथमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ द्वितीयोऽध्यायः। राजोवाच योगेश्वर्याः प्रभावो अयं कथितः च अतिविस्तरात् ब्रूहि तच्चरितं स्वामिन् श्रोतुं कौतूहलं हि मम महादेवी प्रभावं वै श्रोतुं को न वा अभिवाञ्छति यो जानाति जगत्सर्वं तत् उत्पन्नं चराचरं। व्यासोवाच शृणुराजन् प्रवक्ष्यामि विस्तरेण महामते श्रद्धादानाय शान्ताय न ब्रूयात् स तु मन्ददीः
पुरा युद्धम् अभवद्घोरं देवदानवसेनयोः पृथिव्यां पृथिवीपाल महिष आख्ये महीपतौ महिषः नाम राजेन्द्र चकार तव उत्तमं गत्वा हेमगिरौ च उग्रं देवविस्मयकारकम् वर्षाणामयुतं पूर्णं चिन्तयन् हृदि देवतां तस्य तुष्टः महाराज ब्रह्मा लोकपितामहः तत्र आगत्य अब्रवीत् वाक्यं हंसारूढः चतुर्मुखः वरं वरय धर्मात्मन् ददामि तव वाञ्छितं महिष उवाच अमरत्वं देवदेव वाञ्छामि द्रुहिण प्रभो यदा मृत्युभयं न स्यात् तदा कुरु पितामह ब्रह्मोवाच उत्पन्नस्य ध्रुवं मृत्युः ध्रुवं जन्म मृतस्य च सर्वदा मरण उत्पत्तिः सर्वेषां प्राणिनां किल नाशः कालेन सर्वेषां प्राणिनां दैत्यपुङ्गव महामहीधराणां च समुद्राणां च सर्वदा एकं स्थानं परित्यज्य मरणस्य महीपते प्रब्रूहि तं वरं साधो यस्ते मनसि वर्तते महिष उवाच न देवान् मानुषान् दैत्यान् मरणं मे पितामह न देवात् मानुषात् दैत्यात् मरणं मे पितामहः पुरुषात् न च मे मृत्युः योषा मां का हनिष्यति तस्मात् मे मरणं नूनं कामिन्याः कुरु पद्मज अबलाः हन्त मां हन्तुं कथं शक्ता भविष्यति ब्रह्मा उवाच यदि कदापि दैतेन्द्र नार्याः ते मरणं ध्रुवं न नरेभ्यः महाभागा मृतिः ते महिषासुर व्यास उवाच एवं दत्त्वा वरं तस्मै ययौ ब्रह्मा निज आलयं सः अपि दैत्यवरः प्राप निजं स्थानं मुदान्वितः राजोवाच महिषः कस्य पुत्रो असौ कथं जातः महाबली कथं च माहिषं रूपं प्राप्तं तेन महात्मना व्यासोवाच धनोः पुत्रौ महाराज विख्यातौ शितिमण्डले रम्भश्चैव करम्भश्च द्वौ आस्तां दानवोत्तमौ तौ अपुत्रौ महाराज पुत्रार्थं ते पतहूतपः ब्रह्मन् वर्षगणान् कामं पुण्ये पञ्चनदे जले करम्बः तु जले मग्नः चकार परमं तपः वृक्षं रस आलवठं प्राप्य रम्भः अग्निम् असेवथ पञ्चाग्निसाधन आसक्तः स रम्भः तु यदा अभवत् ज्ञात्वा शचीपतिः दुःखम् उद्ययौ दानवौ प्रति गत्वा पञ्चनदे तत्र ग्राहरूपं चकारः वासवः तु करम्बं तं तदा जग्राहपादयोः निजगान च तं दुष्टं करम्बं वृत्रसूदनः भ्रातरं निहतं श्रुत्वा रम्भः कोपं परं गतः स्वशीर्षं पावके होतुम् ऐच्छत् चित्वा करेणः केशपाशे गृहीत्वा आशु वामेन क्रोधसंयुतः दक्षिणेन करेण उग्रं गृहीत्वा खड्गम् उत्तमं चिनत्ति शीर्षं तत्तावत् वह्निना प्रतिबोधितः उक्तश्च दैत्य मूर्खोऽसि स्वशीर्षं चेतुमिच्छसि आत्महत्या अतिदुःखसाध्या कथं त्वं कर्तुमुद्यतः वरं वरय भद्रं ते यस्ते मनसि वर्तते मां म्रियस्व मृत्तेन अद्य किं ते कार्यं भविष्यति व्यास उवाच तत्श्रुत्वा वचनं रम्भः पावकस्य सुभाषितं ततः अब्रवीत् वचः रम्भः त्यक्त्वा केशकलापकं यदि तुष्टो असि देवेश देहि मे वाञ्छितं वरं त्रैलोक्यविजयी पुत्रः स्यात् नः परबलार्दनः अजेयः सर्वथा स स्यात् देवदानवमानवैः कामरूपी महावीर्यः सर्वलोकाभिवन्दितः पावकः तं तथा इति आह भविष्यति तव ईप्सितं पुत्रः तव महाभाग मरणात् विरम अधुना यस्यां चित्ते तु रम्भ त्वं प्रमदायां करिष्यसि तस्यां पुत्रः महाभाग भविष्यति बल अधिकः व्यास उवाच इत्युक्तः वह्निना रम्भः वचनं चित्तरञ्जनं श्रुत्वा प्रणम्य प्राययो वह्निं तं दानवोत्तमः यक्षैः परिवृतं स्थानं रमणीयं श्रियान्वितं दृष्ट्वा चक्रे तदा भावं महिष्यां दानवोत्तमः तन्मत्तायां रूपपूर्णायां विहाय अन्यान् च योषितं सा सम अगाच्च तरसा कामयन्ती मुदान्विता रम्भे अपि गमनं चक्रे रम्भः अपि गमनं चक्रे भवितव्य प्रणोदितः सा तु गर्भवती जाता महिषी तस्य वीर्यतः तां गृहीत्वा पातालं प्रविवेश मनोहरं महिषेभ्यः च तां रक्षन् प्रियाम् अनुत्तमां किल
कदाचित् महिषः च अन्यः कामार्थः ताम् उपाद्रवत् स्वयम् आगत्य तं हन्तुं दानवः सम् उपाद्रवत् स्वरक्षार्थं समागत्य महिषं सम् अताडयत् सो अपि तं निजगान आशु शृङ्गाभ्यां काममोहितः ताडितः तेन तीक्ष्णाभ्यां शृङ्गाभ्यां हृदये भृशं भूमौ पपात तरसा ममार च विमूर्छितः मृते भर्तरि सादीना भयार्ता विद्रुता भृशं सा वेगात् तं वटं प्राप्य यक्षाणां शरणं गता पृष्ठस्थो गतः तत्र महिषः कामपीडितः कामयानः तु तां कामी बलवीर्यं मद उद्धतः रुदती सा भृशं दीना दृष्टा यक्षैः भयातुरा दावमानं च तं वीक्ष्य यक्षाः त्रातुं समाययुः युद्धं समभवद्घोरं यक्षाणां च हय अरिणा शरेण ताडितः तूर्णं पपात धरणीतले मृतं रम्भं समानीय यक्षाहाते परमं प्रियं चित्तायाम् आरोपयामासुः तस्य देहस्य शुद्धये महिषी सा पतिं दृष्ट्वा चितायां रोपितं तदा प्रवेष्टुं सा मतिं चक्रे पतिना सगपावकं वार्यमाणापि यक्षैः सा प्रविवेश हुताशनं ज्वालामालाकुलं साधिपतिम् आदाय वल्लभं महिषः तु चितामध्यात् समुत्तस्थौ महाबलः रम्भः अपि अन्यत् वपुः कृत्वा निःसृतः पुत्रवत्सलः रक्तबीजः अपि असौ जातः महिषो अपि महाबलः अभिषिक्तः तु राज्ये असौ हयारिः असुरोत्तमैः एवं स महिषः जातः रक्तबीजश्च वीर्यवान् अवध्यस्तु सुरैः दैत्यैः मानवैश्च नृपोत्तम इति एतत् कथितं राजन् जन्म तस्य महात्मनः वरप्रदानं च तथा प्रोक्तं सर्वं स विस्तरम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां पञ्चमस्कन्धे महिषासुर उत्पत्तिर्नाम द्वितीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ तृतीयोऽध्यायः। व्यास उवाच एवं स महिषः नाम दानवः वरदर्पितः प्राप्य राज्यं जगत्सर्वं वशे चक्रे महाबलः पृथिवीं पालयामास सागरान्तं भुज अर्जिताम् एकछत्रां निरातङ्कां वैरिवर्गविवर्जितां सेनानिः चिच्चुरः तस्य महावीर्यः मदोत्कटः धनाध्यक्षः तथा ताम्रः सेना आयुधसमावृतः असिलोमा तथा उदर्कः बिडालाख्यः च बाष्कलः त्रिनेत्रो अथ तथा कालबन्धकः बलदर्पितः एते सैन्ययुताः सर्वे दानवाः मेदिनीं तथा आवृत्य संस्थिताः कामं रुद्धां सागरमेखलां करदाश्च कृताः सर्वे भूमिपालाः पुरातनाः निहता ये बल उदग्राः छात्रधर्मव्यवस्थिताः ब्राह्मणाः वशगाः जाताः यज्ञभाग समर्पकाः महिषस्य महाराज निखिले क्षितिमण्डले एकातपत्रं तद्राज्यं कृत्वा स महिषासुरः स्वर्गं जेतुं मनश्चक्रे वरदानेन गर्वितः प्रणिधिं प्रेषयामास हयारिः तु शचीपतिं स सन्देशहरं शीघ्रम् आहूय उवाच दैत्यराट् गच्छ वीरमहाबाहो दूतत्वं कुरु मे अनग ब्रूहि शक्रं दिवं गत्वा निःशङ्कः सुरसन्निधौ मुञ्च स्वर्गं सहस्राच्च यथा इष्टं गच्छ माचिरं सेवां वा कुरु देवेश महिषस्य महात्मनः स त्वां संरक्ष्येत् नूनं राजा शरणमागतं तस्मात् त्वं शरणं याहि महिषस्य शचीपते नो चेत् वज्रं ग्रहाण आशु युद्धाय बलसूदन पूर्वैः जितो असि च अस्माकं जानामि तव पौरुषम् अहल्याझार विज्ञातं बलं ते सुरसङ्गप युध्यस्व व्रज वा कामं यत्र ते रमते मनः। व्यास उवाच तच्छ्रुत्वा वचनं तस्य शक्रः क्रोधसमन्वितः उवाच तं नृपश्रेष्ठ स्मितपूर्वं वचस्तदा न जाने अहं सुमन्दात्मन् यतः त्वं मददर्पितः चिकित्सां संकरिष्यामि रोगस्य अस्य प्रभोः तव अतः परं करिष्यामि मूलस्य अस्य निमूलनं गच्छ दूत तथा ब्रूहि तस्य अग्रे मम भाषितं शिष्टैः दूता न हन्तव्याः तस्मात् त्वां विसृजामि अहं युद्धे चेत् मम आगच्छ युद्धे इच्छा चेत् सम आगच्छ त्वरितः महिषीसुत हयारे त्वद्बलं ज्ञातं
तृण अधः त्वं जड आकृतिः शृङ्गयोः ते करिष्यामि सुदृढं च शरासनं दर्पः शृङ्गबलात् ते अस्ति विदितं कारणं मया विषाणे ते परिच्छिद्य संहरिष्यामि तद्बलम् यद्बलेन अतिपूर्णः त्वं जातो असि बलदर्पितः कुशलः त्वं तदा आघाते न युद्धे महिष अधम व्यास उवाच इत्युक्तः असौ सुरेन्द्रेण स दूतः त्वरितः गतः जगाम महिषं मत्तं प्रणम्य प्रत्युवाचः दूत उवाच राजन् देवाधिपः कामं न त्वां विगणयति असौ मन्यते स्वबलं पूर्णम् एव सैन्य समावृतः यदुक्तं तेन मूर्खेण कथम् अन्यत् ब्रवीमि अहं प्रियं सत्यं च वक्तव्यं भृत्येन पुरतः प्रभोः प्रियं सत्यं च वक्तव्यं प्रभोः अग्रे शुभ इच्छुना इति नीतिः महाराज जागर्ति शुभकारिणी केवलं चेत् प्रियं ब्रूयात् न ते कार्यं भविष्यति परुषं च न वक्तव्यं कदाचित् शुभमिच्छता यथा रिपुमुखात् वाचः प्रसरन्ति विश्व उपमाः तथा भृत्यमुखात् नाथ निस्सरन्ति कथं गिरः यादृशानि इह वाक्यानि तेन उक्तानि महीपते तादृशानि न मे जिह्वा वक्तुम् अर्हति कर्हिचित् व्यासोवाच तच्छ्रुत्वा वचनं तस्य हेतुगर्भं तृण अशनः भृशं कोपपरीतात्मा बभूव महिषासुरः सम् आहूय अब्रवीत् दैत्यान् क्रोधसम्भ्रक्तलोचनः लाङ्गूलं पृष्ठदेशे च कृत्वा मूत्रं परित्यजन् भो दैत्याः सुरेन्द्रः असौ युद्धकामो अस्ति सर्वथा फल उद्योगं कुरुध्वं वै जेतव्यः असौ सुरागमः मदग्रे को भवेत् शूरः कोटिशः चेत् तथाविधाः न बिभेति एकतः कामं हनिष्यामि अद्य सर्वदा शूरः शान्तेषु असौ नूनं तपस्विषु बलादिकः बलकर्ता हि कुहकः लम्पटः परदारहृत् अप्सरोबलसम्मत्तः तपो विघ्नकरः कलः छिद्रप्रहरणः पापः नित्यं विश्वासघातकः नमुचिः निगतो येन कृत्वा सन्धिं दुरात्मना शपथान् विविधान् आदौ कृत्वा भीतेन छद्मना विष्णुस्तु कपट आचार्यः कुहकः शपथाकरः नानारूपधरः कामं बलकृत् दम्भपण्डितः कृत्वा कोल आकृतिं येन हिरण्याक्षः निपातितः हिरण्यकशिपुः येन नृसिंहेन च घातितः न अहं तद्वशगः नूनं भवेयं धनुनन्दनाः विश्वासं नैव गच्छामि देवानां कुत्र कर्हिचित् किं करिष्यति मे विष्णुः इन्द्रः वा बलवत्तरः रुद्रो वापि न मे शक्तः प्रतिकर्तुं रणाङ्गणे त्रिविष्टपं गृहीष्यामि जित्वा इन्द्रं वरुणं यमं धनदं पावकं चैव चन्द्रसूर्यो विजित्य च यज्ञभागभुजः सर्वे भविष्यामः अद्य सोमपाः जित्वा देवसमूहं च विहरिष्यामि दानवैः न मे भयं सुरेभ्यश्च वरदानेन दानवाः मरणं न नरेभ्यश्च नारी किं मे करिष्यति पातालपर्वतेभ्यश्च समाहूय वरान् दानवान् मम सैन्य ईशान् कुर्वन्तु त्वरिताः चराः एको अहं सर्वदेवेशान् विजेतुं दानवाः क्षमः शोभार्थं वः समाहूय नयामि सुरसङ्गमे शृङ्गाभ्यां च कुराभ्यां च हनिष्ये अहं सुरान् किल न मे भयं सुरेभ्यश्च वरदानप्रभावतः अवध्यो अहं सुरगणैः असुरैः मानवैः तथा तस्मात् सज्जा भवन्तु अद्य देवलोकजयाय वै जित्वा सुरालयं दैत्याः विहरिष्यामि नन्दने मन्दारकुसुम आपीडा योषितसमन्विताः कामधेनुपय उत्सिक्ताः सुधापानप्रमोदिताः गीतादि नृत्यलास्य समन्विताः उर्वशी मेनका रम्भा घृताची च तिलोत्तमा प्रमद्वरा महासेना मिश्रकेशी मदोत्कटा विप्रचित्ते प्रभृतयः नृत्यगीतविशारदाः रञ्जयिष्यन्ति वः सर्वान् नाना आसव निषेवनैः सर्वे सज्जा भवन्तु अद्य रोचतां गमनं दिवि
सङ्ग्रामार्थं सुरैः सार्धं कृत्वा मङ्गलमुत्तमं रक्षणार्थं च सर्वेषां भार्गवं मुनिसत्तमं सम् आहूय च सम्पूज्य स्थाप्य यज्ञे गुरुं परं व्यास उवाच इति सन्दिश्य दैत्येन्द्रान् महिषः पापदीः तदा जगाम त्वरितः राजन् भवनं स्वं मुदान्वितः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे भगवती माहात्म्ये सैन्य उद्योगो नाम तृतीयोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ चतुर्थोऽध्यायः। व्यासोवाच गते दूते सुरेन्द्रः अपि समाहूय सुरानत यम वायु धनाद्यश्च वरुणान् इदम् ऊचिवान् महिषः नाम दैतेन्द्रः रम्भपुत्रः महाबलः वरदर्प मदोन्मत्तः माया शतविचक्षणः तस्य दूतो अद्य सम्प्राप्तः प्रेषितः तेन भोः सुराः स्वर्गकामेन लुब्धेन माम् उवाच ईदृशं वचः त्यज देवालयं शक्र यथा इच्छं व्रज वासव सेवां वा कुरु दैत्यस्य महिषस्य महात्मनः दयावान् दानवेन्द्रो असौ सह ते वृत्तिं विधास्यति न तेषु भूतेषु न कुप्यति कदाचन नोच्छेत् युद्धाय देवेश सेना उद्योगं कुरु स्वयं गते मयि स दैतेन्द्रः त्वरितः सम् उपेष्यति इत्युक्त्वा स गतः दूतः दानवस्य दुरात्मनः किं कर्तव्यम् अतः कार्यं चिन्तयध्वं सुरोत्तमाः दुर्बलो अपि न च उपेक्ष्यः शत्रुः बलवतासुराः विशेषेण सदा उद्योगी बलवान् बलदर्पितः उद्यमः किल कर्तव्यः यथा बुद्धि यथा बलं दैवाधीनः भवेत् नूनं जय वा अथ पराजयः सन्धियोगः न च अत्र अस्ति खले सन्धिः निरर्थकः सर्वदा साधुभिः कार्यं विचार्य च पुनः पुनः यानमपि अधुना नैव कर्तव्यं सहसा पुनः प्रेक्षकाः प्रेषणीयाश्च शीघ्रगाः सुप्रवेशकाः इङ्गितज्ञाश्च निस्सङ्गाः निःस्पृहाः सत्यवादिनः सेना अभियोगं प्रस्थानं बलसङ्ख्यां यथा अर्थतः वीराणां च कृत्वा आयान्तु त्वरान्विताः ज्ञात्वा दैत्यपतेः तस्य सैन्यस्य च बलाबलं करिष्यामि ततस्तूर्णं यानं वा दुर्गसङ्ग्रहं विचार्य खलु कर्तव्यं कार्यं बुद्धिमता सदा सहसा विहितं कार्यं दुःखदं सर्वथा भवेत् तस्मात् विमृश्य कर्तव्यं सुखदं सर्वथा बुधैः न अत्र भेदविधिः न्यायः दानवेषु च सर्वथा एकचित्तेषु कार्यौ अस्मिन् तस्मात् चाराः व्रजन्तु वै ज्ञात्वा बलाबलं तेषां पश्चात् नीतिः विचार्य च विधेया विधिवत् तत्त्वज्ञैः तेषु कार्यपरेषु च अन्यथा विहितं कार्यं विपरीत फलप्रदं सर्वथा तद्भवेत् नूनम् अज्ञातम् औषधं यथा व्यासोवाच इति सञ्चिन्त्य तैः सर्वैः प्रणिधिं कार्यवेदिनं प्रेषयामास देवेन्द्रः परिज्ञानाय पार्थिव दूतस्थो त्वरितः गत्वा समागम्य सुराधिपं निवेदयामास तदा सर्वसैन्यबलाबलं ज्ञात्वा तद्बलम् उद्योगं तुराशाट् अतिविस्मितः देवान् अचोदयत् तूर्णं समाहूय पुरोहितं मन्त्रविधां श्रेष्ठं चकार त्रिदशेश्वरः उवाच अंगिरसश्रेष्ठं समासीनं वरासने इंद्र उवाच भो देवगुरो विद्वन् किं कर्तव्यं वदस्वनः सर्वज्ञो असि समुत्पन्ने कार्ये त्वं गतिः अद्यनः दानवः महिषः नाम महावीर्यः मदान्वितः योद्धुकामः सम् आयाति बहुभिः दानवैः वृतः तत्र प्रतिक्रियाकार्या त्वया मन्त्रविदा अधुना तेषां शुक्रः तथा त्वं मे विघ्नहर्ता सुसंयतः व्यास उवाच तत् श्रुत्वा वचनं प्राह तुरासाहं बृहस्पतिः विचिन्त्य मनसा कामं कार्यसाधनतत्परः गुरुरुवाच स्वस्थः भव सुरेन्द्र त्वं धैर्यम् आलम्ब्य मारिष व्यसने च समुत्पन्ने न त्याज्यं धैर्यमाशु वै जया जयौ सुराद्यच्च दैवादीनौ सदैव हि
स्थातव्यं धैर्यमालम्ब्य तस्मात् बुद्धिमता सता भवितव्यं भवति एव जानन्येव शतक्रतो उद्यमः सर्वथा कार्यः यथा पौरुषमात्मनः मुनयो अपि हि मुक्त्यर्थम् उद्यम एकरताः सदा दैवाधीनं च जानन्तः योगध्यानपरायणाः तस्मात् सदा एव कर्तव्यः व्यवहार उदित उद्यमः सुखं भवतु मा वा दैवे का परिदेवना विना पुरुषकारेण कदाचित् सिद्धिम् आप्नुयात् अन्धवत् पुङ्गवत् कामं न तथा मुदमवा आवहेत् कृते पुरुषकारे अपि यदि सिद्धिः न जायते न तत्र दूषणं तस्य दैवाधीने शरीरिणी कार्यसिद्धिः न सैन्ये अस्ति न मन्त्रे न च मन्त्रणे न रथे न आयुधे नूनं दैवाधीनासुराधिप बलवान् क्लेशमाप्नोति निर्बलः सुखमश्नुते बुद्धिमान् क्षुदितः शेते निर्बुद्धिः भोगवान् भवेत् कातरः जयम् आप्नोति शूरः याति पराजयं दैवाधीने तु संसारे कामं का परिदेवना उद्यमे योजयेत् नूनं भवितव्यं सुराधिप दुःखदे सुखदेवापि तत्र तौ न विचिन्तयेत् दुःखे दुःख अधिकान् पश्येत् सुखे पश्येत् सुख अधिकम् आत्मानं हर्षशोकाभ्यां शत्रुभ्यामिव न अर्पयेत् धैर्यमेव अवगन्तव्यं हर्षशोक उद्भवे बुधैः आधैर्यात् यादृशं दुःखं न तु धैर्ये अस्ति तादृशं दुर्लभं सहनत्वं वै समये सुख दुःखयोः हर्षशोक उद्भवः यत्र न भवेत् बुद्धिनिश्चयात् किं दुःखं कस्य वा दुःखं निर्गुणो अहं सदा अव्ययः चतुर्विंश अतिरिक्तो अस्मि किं मे दुःखं सुखं च किं प्राणस्य च्युत्पिपासे द्वे मनसः शोकमूर्छने जरामृत्यु शरीरस्य षड् ऊर्मिरहितः शिवः शोकमोहौ शरीरस्य गुणौ किं मे अत्र चिन्तने शरीरं न अहम् अथवा तत्सम्बन्धी न चापि अहं सप्त एक षोडशादिभ्यः विभिन्नः अहं सदा सुखी प्रकृतिः विकृतिः नाहं किं मे दुःखं सदा पुनः इति मत्वा सुरेश त्वं मनसा भव निर्ममः उपायः प्रथमो अयं ते दुःखनाशे शतक्रतो ममता परमं दुःखं निर्ममत्वं परं सुखं संतोषात् परं नास्ति सुखस्थानं शचीपते अथवा यदि न ज्ञानं ममत्वनाशने किल ततो विवेकः कर्तव्यः भवितव्ये सुराधिप प्रारब्धकर्मणां नाशः न अभोगात् लक्ष्यते किल यद्भावि तद्भवति एव का चिन्ता सुखदुःखयोः सुरैः सर्वैः सहायैः वा बुद्ध्या वा तव सप्तमा सुखं क्षयाय पुण्यस्य दुःखं पापस्य मारिष तस्मात् सुखक्षये हर्षः कर्तव्यः सर्वथा बुधैः अथवा मन्त्रयित्वा अद्य कुरु यत्नं यथाविधि कृते यत्ने महाराज भवितव्यं भविष्यति इति श्रीमद्भागवते महापुराणे अष्टादशसहस्रां संहितायां पञ्चमस्कन्धे इन्द्रादिदेवैः सुरगुरुणा सह परामर्शवर्णनं नाम चतुर्थोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ पंचमोऽध्यायः। व्यास उवाच इति श्रुत्वा सहस्राक्षः पुनराह बृहस्पतिं युद्ध उद्योगं करिष्यामि हयारेः नाशनाय वै न उद्यमेन विना राज्यं न सुखं न च वै यशः निरुद्यमं न शंसन्ति कातराः न च स उद्यमाः यतीनां भूषणं ज्ञानं सन्तोषः हि द्विजन्मनाम् उद्यमः शत्रुहननं भूषणं भूतिम् इच्छताम् उद्यमेन हतः त्वाष्टः नमुचिः बल एव च तथा येनं निहनिष्यामि महिषं मुनिसत्तम बलं देवगुरुः त्वं मे वज्रम् आयुधम् उत्तमं सहायः तु हरिः नूनं तथा उमापतिः अव्ययः रक्षोघ्नान् पठ मे साधो
करोमि अद्य समुद्यमं स्वसैन्य अभिनिवेशाञ्च महिषं प्रति मानद। व्यासोवाच इत्युक्तः देवराजेन वाचस्पतिः उवाचः सुरेन्द्रं युद्धसंरक्तं स्मितपूर्वं वचः तदा बृहस्पतिरुवाच प्रेरयामि न च अहं त्वां न च निर्वारयामि अहं संदिग्धे अत्र जये कामं युध्यतः च पराजये न ते अत्र दूषणं किञ्चित् भवितव्ये शचीपते सुखं वा यदि वा दुःखं विहितं च भविष्यति न मया तत् परिज्ञातं भावि दुःखं सुखं तदा यद् भार्याहरणे प्राप्तं पुरा वासव वेत्सीः शशिना मे हृता भार्या मित्रेण अमित्रकर्षण स्व आश्रमस्थेन सम्प्राप्तं दुःखं सर्वसुख अपहं बुद्धिमान् सर्वलोकेषु विदितः अहं सुराधिप क्वा मे गता तदा बुद्धिः यदा भार्या हृता बलात् तस्मात् उपायः कर्तव्यः बुद्धिमद्भिः सदा नरैः कार्यसिद्धिः सदा नूनं दैवादीनाः सुराधिप व्यासोवाच तच्छ्रुत्वा वचनं सत्यं गुरोः सा अर्थं शचीपतिः ब्रह्माणं शरणं गत्वा नत्वा वचनमब्रवीत् पितामहः सुराध्यक्ष दैत्यः महिषसंज्ञकः गृहीतुकामः स्वर्गं मे बल उद्योगं करोति अलम् अन्ये च दानवाः सर्वे तत्सैन्यं समुपस्थिताः योद्धुकामाः महावीर्याः सर्वे युद्धविशारदाः तेन अहं भीतो अस्मि त्वत्सकाशम् इह आगतः सर्वज्ञो असि महाप्राज्ञ साहाय्यं कर्तुमर्हसि ब्रह्मा उवाच गच्छामः सर्वे एव अद्य कैलासं त्वरिता वयं शङ्करं पुरतः कृत्वा विष्णुं च बलिनां वरं ततो युद्धं प्रकर्तव्यं सर्वैः सुरगणैः सह मिलित्वा मन्त्रमादाय देशं कालं विचिन्त्य च बलाबलम् अविज्ञाय विवेकम् अपहाय च साहसं तु प्रकुर्वाणः नरः पतनं रुच्छति व्यास उवाच तन्निशम्य सहस्राक्षः कैलासं निर्जगामः ब्रह्माणं पुरतः कृत्वा लोकपालसमन्वितः तुष्टाव शङ्करं गत्वा वेदमन्त्रैः महेश्वरं प्रसन्नं पुरतः कृत्वा ययौ विष्णुपुरं प्रति स्तुत्वा तं देवदेवेशं कार्यं प्रोवाच च आत्मनः महिषात् तद्भयं च उग्रं वरदान मद उद्धतात् तदा आकर्ण्य भयं तस्य विष्णुः देवान् उवाचः करिष्यामः वयं युद्धं हनिष्यामः तु दुर्जयम् व्यास उवाच इति ते निश्चयं कृत्वा ब्रह्मा विष्णु हरि ईश्वराः स्वानि समारुह्य वाहनानि ययुः सुराः ब्रह्मा हंसमारूढः विष्णुः गरुडवाहनः शङ्करः वृषभारूढः वृत्रः गजसंस्थितः मयूरवाहनः स्कन्दः यमः महिषवाहनः कृत्वा सैन्यसमायोगं यावत् ते निर्ययुः सुराः तावत् दैत्यबलं प्राप्तं दृप्तं महिषपालितं तत्र अभूत् तुमुलं युद्धं देवदानवसैन्ययोः बाणैः खड्गैः तदा प्रासैः मुसलैः च परश्वदैः गदाभिः कट्पट्टिशैः शूलैः चक्रैश्च शक्तितोमरैः मुद्गरैः बिन्दिपालैश्च हलैः च एव अतिदारुणैः अन्यैश्च विविधैः अस्त्रैः निर्जग्नुः ते परस्परं सेनानीः चिच्छुरः तस्य गजारूढः महाबलः मघवन्तं पञ्चभिहितैः सायकैः समताडयत् तुराषाडपि तान् चित्वा बाणैः बाणान् त्वरितान्वितः हृदये च अर्धचन्द्रेण ताडयामास तं कृती बाणाहतः तु सेनानीः प्राप मूर्छां गजोपरि करिणं व्रजगातेन स जगान करे ततः तद्वज्र अभिगतः नागः भग्नः सैन्यं जगामः दृष्ट्वा तं दैत्यराट् कृतः बिडाल आख्यम् अथ अब्रवीत् गच्छ वीर महाबाहो जहि इन्द्रं मदगर्वितं वरुणादीन् परान् देवान् हत्वा आगच्छ मम अन्तिकम् व्यास उवाच तच्छ्रुत्वा वचनं तस्य बिडाल आख्यः महाबलः आरुह्य वारणं मत्तं जगाम त्रिदशाधिपं वासवः तं समायान्तं दृष्ट्वा क्रोधसमन्वितः जगान विशिकैः तीक्ष्णैः आशीविषसमप्रभैः स तु चित्वा शरां स्तूर्णं स्वशरैः चापनिसृतैः पञ्चाशद्भिः जगान आशु वासवं च शिलीमुखैः तथा इन्द्रोऽपि च तान् बाणान् चित्वा कोपसमन्वितः जगान विशिकैः तीक्ष्णैः आशीविष समप्रभैः स तु चित्वा शरां स्तूर्णं स्वशरैः चापनिसृतैः गदया ताडयामास गजं तस्य करोपरि स्वकरे निगतः नागः चकार आर्तस्वरं मुहुः परिवृत्य जगान आशु दैत्यसैन्यं भयातुरं दानवः तु गजं वीक्ष्य परावृत्य गतं रणात् समाविश्य रथे रम्ये जगाम आशु सुरान् रणे तुराषाडपि तं वीक्ष्य रथस्थं पुनरागतम् अहनत्
तत् विशिकैः तीक्ष्णैः आशीविषसमप्रभैः सः अपि क्रुद्धः चकार उग्रां बाणवृष्टिं महाबलः बभूव तुमलं युद्धं तयोः तत्र जय ईशिनोः इन्द्रस्तो बलिनं दृष्ट्वा कोपेन आकुलित इन्द्रियः जयन्तम् अग्रतः कृत्वा युयुधे तेन संयुतः जयन्तः तोषितैः बाणैः तं जगान स्तन अन्तरे पञ्चभिः प्रबल आकृष्टैः असुरं मदगर्वितं स बाण अभिगतः तावत् निपपात रथोपरि अतिवाह्य रथं सूतः निर्जगाम रणाजिरात् तस्मिन् विनिर्गते दैत्ये बिडालाख्ये अथ मूर्छिते जयशब्दः महानासीत् दुन्दुभीनां च निस्वनः सुराः प्रमुदिताः सर्वे तुष्टुवुः तं शचीपतिं जगुः गन्धर्वपतयः ननृतुश्च अप्सरोगणाः चुकोपमहिषः श्रुत्वा जयशब्दं सुरैः कृतं प्रेषयामास तत्र एव ताम्रं परमदापहम् ताम्रस्थो बहुभिः सार्धं समागम्य रणाजिरे शरवृष्टिं चकार आशु तडित्वान् इव सागरे वरुणः पाशमुद्यम्य जगाम त्वरितः तदा यमश्च महिषारूढः दण्डमादाय निर्ययौ तत्र युद्धमभूत् घोरं देवदानवयोः मितः बाणैः खड्गैश्च मुसलैः शक्तिभिश्च परश्वदैः दण्डेन निगतः ताम्रः यमहस्त उद्यतेन च न चचाल महाबाहुः संग्राम अङ्गणतः तदा चापमाकृष्य वेगेन मुक्त्वा तीव्रान् शिलीमुखान् इन्द्रादीन् अहनत् तूर्णं ताम्रः तस्मिन् रणाजिरे ते अपि देवाः शरैः दिव्यैः निशितैश्च शिलाशितैः निजग्नुः दानवान् क्रुद्धाः तिष्ठ तिष्ठ इति चुक्रुषुः निगतः तैः सुरैः दैत्याः मूर्छामापरणाङ्गने हाहाकारः महानासी दैत्यसैन्ये भयातुरे इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे दैत्यसैन्यपराजयः नाम पञ्चमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ षष्ठोऽध्यायः। व्यास उवाच ताम्रे अथ मूर्छिते दैत्ये महिषः क्रोधसंयुतः समुद्यम्य गदां गुर्वीं देवानुपजगामः तिष्ठन्तु अद्य सुराः सर्वे हन्मि अहं गदया किल सर्वे बलिभुजः कामं बलहीनाः सदैव हि इत्युक्त्वा असौ गजारूढं सम्प्राप्य मदगर्वितः जगान गदया तूर्णं बाहुमूले महाभुजः सौ अपि वज्रेण घोरेण चिच्छेद आशु गदां च तां प्रकर्तुकामः त्वरितः जगाम महिषं प्रति हयारिः अपि कोपेन खड्गमादाय सुप्रभं ययौ इन्द्रं महावीर्यं प्रहरिष्यन् इव अन्तिकं बभूव च तयोः युद्धं सर्वलोकभयावहम् आयुधैः विविधैः तत्र मुनिविस्मयकारकं चकार आशु तदा दैत्यः मायां मोहकरीं किल शाम्बरीं सर्वलोकग्नीं मुनीनामपि मोहिनीं कोटिशः महिषाः तत्र तद्रूपाः तत्पराक्रमाः ददृशुः स आयुधाः सर्वे निघ्नन्तः देववाहिनीं मघवा विस्मितः तत्र दृष्ट्वा तां दैत्यनिर्मितां बभूव अतिभय उद्विग्नः माया मोहकरीं किल वरुणो अपि सुसन्त्रस्तः तथैव धननायकः यमः हुताशनः सूर्यः शीतरश्मिः भयातुरः पलायनपराः सर्वे बभूवुः मोहिताः सुराः ब्रह्मा विष्णुमहेशानां स्मरणं चक्रुः उद्यताः तत्र आजग्मुश्च कः अजः ईशाः स्मृतमात्राः सुरोतमाः हंसताक्षर्यवृषारूढाः त्रातुकामाः वरायुधाः शौरिः ता मोहिनीं दृष्ट्वा सुदर्शनम् अथ उज्ज्वलं मुमोच तत्तेजसा एव माया सा विलयं गता वीक्ष्य तान् महिषः तत्र सृष्टिस्थिति अन्तकारिणः योद्धुकामः सम् आदाय परिगं सम् उपाद्रवत् महिषाख्यः महावीरः सेनानीः चिचुरः तथा उग्र आस्यश्च उग्रवीर्यश्च दुद्रुवुः युद्धकामुकाः असिलोमा त्रिनेत्रश्च बाष्कलः अन्धकः एव च एते च अन्ये च बहवः युद्धकामाः विनिर्ययुः सन्नद्धाः धृतचापाः ते रथारूढाः मद उद्धताः परिववृहुः सुरान् सर्वान् वृका इव सुवत्सकान् बाणवृष्टिं ततः चक्रुः दानवाः मदगर्विताः सुराश्चापि तथा चक्रुः परस्परजिगांसवः अन्धकः हरिमासाद्य पञ्चबाणान् शिलाशितान् मुमोच विषसन्दिग्धान् कर्णाकृष्टान् महाबलान् वासुदेवः अपि सम्प्राप्तान् विशिकान्
आशुगैः तदा चिच्छेदतान् पुनः पञ्च मुमोच रिपुनाशनः तयोः परस्परं युद्धं बभूव हरिदैत्ययोः बाण असि चक्र मुसलैः गदा शक्ति परश्वदैः महेश अंधकयोः युद्धं तुमुलं लोमहर्षणं पञ्चाशद्दिनपर्यन्तं बभूव च परस्परम् इन्द्रबाष्कलयोः तद्वत् महिषासुर रुद्रयोः यम त्रिनेत्रयोः तद्वत् महाहनुः धनेशयोः असिलोम वरुणयोः युद्धं परमदारुणं गरुडं गदया दैत्यः जगान हरिवाहनं स गदापात खिन्न अङ्गः निश्वसन् अन्वतिष्ठत शौरिः तं दक्षिणेन आशु हस्तेन परिसान्त्वयन् स्थिरं चकार देवेशः वैनतेयं महाबलं समाकृष्य धनुषार्ङ्गं मुमोच विशिकान् बहून् अन्धक उपरि गोकोपेन हन्तु कामः जनार्दनः दानवो अपि च तान् बाणान् चिच्छेद स्वशरैः शितैः पञ्चाशद्भिः हरिं कोपात् जगान च शिलाशितैः वासुदेवोऽपि तान् स्तूर्णं वञ्चयित्वा शरोत्तमान् चक्रं मुमोच वेगेन सहस्र आरंशु दर्शनं त्यक्तं सुदर्शनं दूरात् स्वचक्रेण न्यवारयत् ननाद च महाराज देवान् सम्मोहयन्निव दृष्ट्वा तु विफलं जातं चक्रं देवस्य शार्गिणः जग्मुः शोकं सुराः सर्वे जहर्षुः दानवाः तथा वासुदेवः अपि तरसा दृष्ट्वा देवान् शुचावृतान् गदां कौमोदकीं धृत्वा दानवं सम् उपाद्रवत् तं जगानातिवेगेन मूर्ध्नि मायाविनं हरिः स गदा अभिगतः भूमौ निपपात अतिमूर्छितः तं तथापति तं वीक्ष्य हयारिः अतिकोपनः आजगाम रमानाथं त्रासयन् अतिगर्जितैः वासुदेवो अपि तं दृष्ट्वा सम् आयान्तं क्रुधान्वितं चापज्यानिनदं च उग्रं चकार नन्दयन् सुरान् शरवृष्टिं चकार आशु भगवान् महिष उपरि सो अपि चिच्छेद बाणवोगैः तान् शरान् गगनईरितान् तयोः युद्धम् अभूत् राजन् परस्पर भयावहं गदया ताडयामास केशवः मस्तक उपरि स गदा अभिगतः मूर्ध्नि पपात उर्व्यां सुमूर्छितः हाहाकारः महानासीत् सैन्ये तस्य सुदारुणः स विहाय व्यतां दैत्यः मुहूर्तात् उत्थितः पुनः गृहीत्वा परिगं शीर्षैः जगान मधुसूदनं परिगेण आहतः तेन मूर्छामाप जनार्दनः मूर्छितं तम् उवाह आशु जगाम गरुडः रणात् परावृत्ते जगन्नाथे देवाः इन्द्रपुरोगमाः भयं प्रापुः सुदुःखार्ताः चुक्रुशुश्च रणाजिरे क्रन्दमानान् सुरान् वीक्ष्य शङ्करः शूलभृत्तदा महिषं तरसा अभ्येत्य प्राहरद् रोषसंयुतः सो अपि शक्तिं मुमोच अत शङ्करस्य उरसि स्फुटं जगर्ज स च दुष्टात्मा वञ्चयित्वा त्रिशूलकं शङ्करो अपि तदा पीडां न प्रापुः उरसि ताडितः तं जगान त्रिशूलेन कोपात् अरुणलोचनः संलग्नं शङ्करं दृष्ट्वा महिषेन दुरात्मना आजगाम हरिः तावत् त्यक्त्वा मूर्छां प्रहारजा महिषस्थो तदा वीक्ष्य सम्प्राप्तौ हरिशङ्करौ युद्धकामौ महावीर्यौ चक्रशूलधरौ वरौ कोपयुक्तः बभूव असौ दृष्ट्वा तौ सम् उपागतौ जगाम सम्मुखः तावत् सङ्ग्रामार्थं महाभुजः माहिषं वपुरास्ताय दुन्वन् पुच्छं सम् उत्कटं चकार भैरवं नादं त्रासयन् अमरान् अपि दुन्वन् शृङ्गे महाकायः दारुणः जलदः यथा शृङ्गाभ्यां पर्वतान् शृङ्गान् चिक्षेप वृषम् उत्कटान् दृष्ट्वा तौ तु महावीर्यौ दानवं देवसप्तमौ चक्रतुः बाणवृष्टिं च दानव उपरि दारुणां कुर्वाणौ बाणवृष्टिं तौ दृष्ट्वा हरिहरौ हरिः चिक्षेप गिरिशृङ्गं तु पुच्छेन आवृत्य दारुणम् आपतन्तं गिरिं वीक्ष्य भगवान् सात्वतां पदिः विशिकैः शतदा चक्रे चक्रेण आशु जगानतं हरिचक्र आहतः संख्ये मूर्छामाप स दैत्यराट् उत्तस्थौ च क्षणाप्नूनं मानुषं वपुरास्थितः गदापाणिः महाघोरः दानवः पर्वतोपमः मेघनादं ननाद उच्चैः भीषयन् अमरान् अपि तच्छ्रुत्वा भगवान् विष्णुः पाञ्चजन्यं समुज्ज्वलं पूरयामास तरसा शब्दं कर्तुं करस्वरं तेन शब्देन शङ्कस्य भयत्रस्ताः च दानवाः बभूवुः मुदिताः देवाः ऋषयश्च तपोधनाः इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रं संहितायां पञ्चमस्कन्धे महिषासुरसैन्येन महासुरस्य इन्द्र
आदिदेवैः सह युद्धवर्णनं नाम षष्ठोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ सप्तमोऽध्यायः। व्यास उवाच असुरान् महिषः दृष्ट्वा विषण्णमनसः तदा त्यक्त्वा तन्माहिषं रूपं बभूव मृगराडसौ कृत्वा नादं महाघोरं विस्तार्य च महासठां पपादसुरसेनायां त्रासयन् नखदर्शनैः गरुडं च नख आघातैः कृत्वा रुधिरविप्लुतं जगान च भुजे विष्णुं नख आघातेन केसरी। वासुदेवः अपि तं दृष्ट्वा चक्रमुद्यम्य वेगवान् हन्तुकामः हरिः कामम् अवाप आशु क्रुधान्वितः यावद् हयरिपुं वेगात् चक्रेण अभिजगान तं तावत् सः अतिबलः शृङ्गाभ्यां न्यहनत् हरिं। वासुदेवः विषाणाभ्यां ताडितः उरसि विह्वलः पलायनपरः वेगात् जगाम भुवनं निजं गतं दृष्ट्वा हरिं कामं शङ्करो अपि भयान्वितः अवध्यं तं परं मत्वा ययौ कैलासपर्वतं ब्रह्मापि च निजं धाम त्वरितः प्रययौ भयात् मघवा वज्रम् आलभ्य तस्थौ आजौ महाबलः वरुणः शक्तिमालभ्य धैर्यम् आलम्भ्य संस्थितः यमो अपि दण्डमाधाय यत्तः समर तत्परः ततो यक्षाधिपः कामं बभूव रणतत्परः पावकः शक्तिमाधाय तत्र अभूत् युद्धमानसः नक्षत्र अधिपतिः सूर्यः समवेतौ स्थितौ उभौ वीक्ष्य तं दानवश्रेष्ठं युद्धाय कृतनिश्चयौ एतस्मिन् अन्तरे क्रुद्धं दैत्यसैन्यं सम् अभ्यगात् विसृजन् बाणजालानि क्रूर अहि सदृशानि च कृत्वा हि माहिषं रूपं भूपतिः संस्थितः तदा देवदानवयोद्धानां निनादः तुमुलो अभवत् ज्याघातश्च तलाघातः मेघनादसमो अभवत् संग्रामे सुमहाघोरे देवदानवसेनयोः शृङ्गाभ्यां पर्वतान् शृङ्गान् चिक्षेप स महाबलः जगान सुरसङ्गाश्च दानवः मदगर्वितः कुराघातैः तथा देवान् पुच्छस्य भ्रमणेन च स जगान रुषाविष्टः महिषः परम अद्भुतः ततो देवाः स गन्धर्वाः भयम् आजग्मुः उद्यताः मघवा महिषं दृष्ट्वा पलायनपरः अभवत् सङ्गरं सम्परित्यज्य गते शक्रे शचीपतौ यमो धनाधिपः पाशि जग्मुः सर्वे भयातुराः महिषः अपि जयं मत्वा जगाम स्वगृहं ततः ऐरावतं गजं प्राप्य त्यक्तम् इन्द्रेण गच्छता तथा उच्चैश्रवसं बाणोः कामधेनुं पयस्विनीं स्वसैन्य संवृतः तोर्णं स्वर्गं गन्तुं मनोददे तरसा देवसदनं गत्वा स महिषासुरः जग्राह सुरराज्यं वै त्यक्तं देवैः भयातुरैः इन्द्र आसने तथा रम्ये दानवः समुपाविशत् दानवान् स्थापयामास देवानां स्थानकेषु सः एवं वर्षशतं पूर्णं कृत्वा युद्धं सुदारुणम् अवाप ऐन्द्रपदं कामं दानवः मदगर्वितः निर्जराः निर्गताः नाकात् तेन सर्वे अतिपीडिताः एवं बहूनि वर्षाणि बभूवुः गिरिगह्वरे शान्ताः सर्वे तदा राजन् ब्रह्माणं शरणं ययुः प्रजापतिं जगन्नाथं रजो रूपं चतुर्मुखं पद्मासनं वेदगर्भं सेवितं मुनिभिः सुजैः मरीचिप्रमुखैः शान्तैः वेदवेदाङ्गपारगैः किन्नरैः सिद्धगन्धर्वैः चारण उरगपन्नगैः तुष्टुवुः भयभीताः ते देवदेवं जगद्गुरुं देवावूचुः धातः किमेतदखिलार्तिहर जन्म अभिवीक्ष्य न दयां कुरुषे सुरान् यत् सम्पीडितान् रणजितान् असुर अधिपेन स्थानच्युतान् गिरिगुहाकृत सन्निवासान् पित्रान् पिता किम् अपराध शतैः समेतान् संत्यज्य लोभरहितः कुरुते अधिदुस्तान् यः त्वं सुरान् तव पदाम्बुज भक्तियुक्तान् दैत्यार्दितांश्च कृपणान् यद् उपेक्षसे अद्य अमरभुवनराज्यं तेन भुक्तं नितान्तं मखः हविः अपि योग्यं ब्राह्मणैः आददाति सुरतरुवरपुष्पं सेवते असौ दुरात्मा जलनिधिनिधिभूतां गाम् असौ सेवते तां किं वा गृणीमः सुरकार्यम् अद्भुतं जानासि देवेश चुरारिचेष्टितं ज्ञानेन सर्वं त्वम् अशेषकार्यवित् तस्मात् प्रभो ते प्रणताः स्म पादयोः यत्रापि कुत्रापि गतान् सुरान् असौ नानाचरित्रः खलु पापमानसः पीडां करोति एव स दुष्टचेष्टितः त्रातासि देवेश विदेहि शं विभो
नो चेद्वयं दावमहाग्निपीडिताः कं शान्तिकर्तारम् अनन्ततेजसं यामः प्रजेशं शरणं सुरेष्ठं दातारमाद्यं परिमुच्य किं शिवं व्यासोवाच इति स्तुत्वा सुराः सर्वे प्रणेमुहूतं प्रजापतिं बद्ध अञ्जलिपुटाः सर्वे विषण्णवदनाः वृषम् तां तथा पीडितान् दृष्ट्वा तदा लोकपितामहः उवाच श्लक्ष्णया वाचा सुखं सञ्जनयन्निव ब्रह्मोवाच किं करोमि सुराः कामन् दानवः वरदर्पितः स्त्रीवद्यः असौ न पुंवद्यः विधेयं तत्र किं पुनः व्रजामो अद्य सुराः सर्वे कैलासं पर्वतोत्तमं शङ्करं पुरतः कृत्वा सर्वकार्यविशारदं ततो व्रजाम वैकुण्ठं यत्र देवः जनार्दनः मिलित्वा देवकार्यं च विमृशामः विशेषतः इत्युक्त्वा हंसमारुह्य ब्रह्मकार्यसमुच्चये देवांश्च पृष्ठतः कृत्वा कैलास अभिमुखो ययौ तावत् शिवः अपि तरसा ज्ञात्वा ध्यानेन पद्मजम् आगच्छन्तं सुरैः सार्धं निर्गतः स्वगृहात् बहिः दृष्ट्वा परस्परं तौ तु कृत अभिवादनौ वृषं प्रणतौ च सुरैः सर्वैः सन्तुष्टौ बभूवतुः आसनानि पृथक् दत्त्वा देवेभ्यः गिरिजापतिः उपवेष्टेषु तेषु एव निशसाद आसने स्वके कृत्वा तो कुशलप्रश्नं ब्रह्माणं वृषभध्वजः पप्रच्छ कारणं देवान् कैलास आगमने विभुः शिव उवाच किमत्र आगमनं ब्रह्मन् कृतं देवैः स वासवैः भवता च महाभाग ब्रूहि तत्कारणं किल ब्रह्मोवाच महिषेण सुरेशान् पीडिताः स्वः निवासिनः भ्रमन्ति गिरिदुर्गेषु भयत्रस्ताः स वासवाः यज्ञभुक् महिषः जातः तथा अन्ये शत्रवः पीडिता लोकपालाः त्वाम् अद्य शरणं गताः मया ते भवनं शम्भो प्रापिताः कार्यगौरवात् यद्युक्तं तद्विदत्स्व अद्य सुरकार्यं सुरेश्वर त्वयि भारो अस्ति सर्वेषां देवानां भूतभावना इति तद्वचन व्यास उवाच इति तद्वचनं श्रुत्वा शङ्करः प्रहसन्निव वचनं श्लक्ष्णया वाचा प्रोवाच पद्मजं प्रति शिव उवाच भवता एव कृतं कार्यं वरदानात् पुरा विभो अनर्थं च देवानां किं कर्तव्यम् अतः परम् ईदृशः बलवान् शूरः सर्वदेव भयप्रदः का समर्था वरानारी तं हन्तुं मददर्पितं न मे भार्या न ते भार्या सङ्ग्रामं गन्तुमर्हति गत्वा एव ते महाभागे युयुधाते कथं पुनः इन्द्राणि च महाभागा न युद्धकुशलानि अस्ति का अन्या हन्तुं समर्था अस्ति तं पापं मददर्पितं मम इदं मतम् अद्यैव गत्वा देवं जनार्दनं सुद्वातं देवकार्याय प्रेरयामः सुसत्वरं सः अतिबुद्धिमतां श्रेष्ठः विष्णुः सर्वार्थसाधने मिलित्वा वासुदेवं वै कर्तव्यं कार्यचिन्तनं प्रपञ्चेन च बुद्ध्या स संविधास्यति साधनं व्यासोवाच इति रुद्रवचः श्रुत्वा ब्रह्माद्याः सुरसत्तमाः उत्थिताः ते तथा इति उक्त्वा शिवेन सत्वराः स्वकीयैः वाहनैः सर्वे यैः विष्णुपुरं प्रति मुदिताः शकुनान् दृष्ट्वा कार्यसिद्धिकरान् शुभान् बभुः वाताः शुभाः शान्ताः सुगन्धाः शुभशंसिनः पक्षिणश्च शिवावाचः तत्र ऊचुः पति सर्वशः निर्मलं च अभवत् व्योम दिशश्च विमलाः तथा गमने तत्र देवानां सर्वं शुभम् इव अभवत् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्रां संहितायां पञ्चमस्कन्धे पराजितदेवतानां शङ्करशरणगमनवर्णनं नाम सप्तमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ अष्टमोऽध्यायः। व्यास उवाच तरसा ते अथ सम्प्राप्य वैकुण्ठं विष्णुवल्लभं ददृशुः सर्वशोभाढ्यं दिव्यसद्मविराजितं सरः वापि सरिद्भिश्च संयुतं सुखदं शुभं हंससारसचक्राक्वैः कूजद्भिश्च विराजितं चम्पक अशोक कल्हार मंदार बकुल आवृतैः मल्लिका तिलक आम्रातयुतैः करबक आदिभिः कोकिलारव रावसन्नादैः वेशिकण्डैः नृत्य रञ्जितैः भ्रमर अराव रम्यैश्च दिव्यैः उपवनैः युतं सुनन्दनन्दन आद्यैश्च पार्षदैः भक्तितत्परैः संस्तुवद्भिः युतं भक्तैः अनन्य भववृत्तिभिः प्रासादैः रत्नखचितैः काञ्चनैः चित्रमण्डितैः
अब्रह्मलिगैः विराजद्भिः संयुतं शुभसद्मकैः गायद्भिः देवगन्धर्वैः नृत्यद्भिः अप्सरोगणैः रञ्जितं किन्नरैः शश्वद्रक्तकण्ठैः मनोहरैः मुनिभिश्च तथा शान्तैः वेदपाठकृत आदरैः सुवद्भिः श्रुतिसूक्तैश्च मण्डितं सदनं हरेः ते च विष्णुगृहं प्राप्य द्वारपालौ शुभाकृतिः वीक्ष्य ऊचुः जय विजयौ हेम यष्टिधरौ स्थितौ गत्वा एकः अपि उभयोः मध्ये निवेदयतु संगतान् द्वारस्थान् ब्रह्मरुद्रादीन् विष्णुदर्शनलालसान् व्यास उवाच विजयः तद्वचः श्रुत्वा गत्वा अथ विष्णुसन्निधौ सर्वान् समागतान् देवान् प्रणम्य उवाच सत्वरः विजय उवाच देवदेव महाराज रमाकान्त सुरारिहन् समागताः सुरा सर्वे द्वारि तिष्ठन्ति वैविभो ब्रह्मा रुद्रः तथा इन्द्रश्च वरुणः पावको यमः स्तुवन्ति वेदवाक्यैः त्वाम् अमराः दर्शनार्थिनः व्यास उवाच तत्र श्रुत्वा वचनं विष्णुः विजयस्य स रमापतिः निर्जगाम गृहातूर्णं सुरान् समधिक उत्सवः गत्वा वीक्ष्य हरिः देवान् द्वारस्थान् श्रमकर्षितान् प्रीतिप्रवणया दृष्ट्या प्रीणयामास दुःखितान् प्रेणयमुहूते सुराः सर्वे देवदेवं जनार्दनं तुष्टुवुश्च सुरारिघ्नं वाग्भिः वेद विनिश्चितम् देवावूचुः देवदेव जगन्नाथ सृष्टिस्थिति अंतकारक दया सिंधो महाराज त्राहि नः शरणागतान् विष्णुः उवाच विशन्तु निर्जराः सर्वे कुशलं कथयन्तु वः आसनेषु किमर्थं वै मिलिताः समुपागताः चिन्तातुराः कथं जाताः विषण्णाः दीनमानसाः ब्रह्मरुद्रेण सहिताः कार्यं प्रब्रूत सत्वरं देवावूचुः महिषेन महाराज पीडिताः पापकर्मणा आसाध्येन अधितुष्टेन वरदृप्तेन पापिना यज्ञभागान् असौ भुङ्क्ते ब्राह्मणैः प्रतिपादितान् अमराः गिरिदुर्गेषु भ्रमन्ति च भयातुराः वरदानेन दातुः सः दुर्जयः मधुसूदन तस्मात् त्वां शरणं प्राप्ताः ज्ञात्वा तत्कार्यगौरवं समर्थोऽसि उद्धर्तुं दैत्य मायाविशारद कुरु कृष्ण वदोपायं तस्य दानवमर्दन धात्रा तस्मै वरो दत्तः हि अवध्यः असि नरैः किल का स्त्री तु एवं विदा बाला या हन्यात् तं शठं रणे उमा मा वा शची विद्या का समर्था अस्य दघातने महिषस्य अतिदुष्टस्य वरदान बलातपि विचिन्त्य बुद्ध्या यत्सर्वं मरणस्य अस्य कारणं कुरु कार्यं च देवानां भक्तवत्सल बुधर व्यास उवाच श्रुत्वा तद्वचनं विष्णुः तानुवाच हसन्निव युद्धं कृतं पुरा अस्माभिः तथापि न मृतः हि असौ अद्य सर्वसुराणां वै तेजोभिरूपसम्पदा उत्पन्ना च एव वरारोहा सा हन्यात् तं रणे बलात् हयारिं वरदृप्तं च माया शता विशारदं हन्तुं योग्या भवेत् नारी शक्ति अंशैः निर्मिता हि नः प्रार्थयन्तु च तेजः अंशात् त्रयः अस्माकं तथा पुनः उत्पन्नैः तैः च तेजो अंशैः तेजो राशिः भवेत् यथा आयुधानि वयं दद्मः सर्वे रुद्रपुरोगमाः तस्यै सर्वाणि दिव्यानि त्रिशूल आदीनि यानि च सर्व आयुधधरा नारी सर्वतेजः समन्विता हनिष्यति दुरात्मानं तं पापं मदगर्वितं व्यास उवाच इत्युक्तवती देवेशे ब्रह्मणः वदनात् ततः स्वयमेव उद्बभौ तेजो राशिः च अतीव दुस्सहः रक्तवर्णं शुभाकारं पद्मरागमणिप्रभं किञ्चित् शीतं तदा च उष्णं मरीचि जालमण्डितं निःसृतं हरिणा दृष्टं हरेण च महात्मना विस्मितौ तौ महाराज बभूवुः उरुक्रमौ शङ्करस्य शरीरात् निःसृतं महदद्भुतं रौप्यवर्णम् अभूत् तीव्रं दुर्दर्शं दारुणं महत् भयङ्करं च दैत्यानां देवानां विस्मयप्रदं घोररूपं गिरिप्रख्यं तमो गुणमिव अपरं ततो विष्णुशरीरात् तेजो राशिमिव अपरं नीलं सत्त्वगुणोपेतं प्रादुरास महाद्युतिः ततश्च इन्द्रशरीरात् विचित्ररूपं दुरासदम् आविरासीत् सुसंवृतं तेजः सर्वगुणात्मकं कुबेर यम वह्नीनां शरीरेभ्यः समन्ततः निश्चक्राम महत्तेजः
वरुणस्य तथैव च अन्येषां चैव देवानां शरीरेभ्यः अतिभास्वरं निर्गतं तन्महातेजो राशिः आसीत् महा उज्ज्वलः तं दृष्ट्वा विस्मिताः सर्वे देवाः विष्णुपुरोगमाः तेजो राशिं महादिव्यं हिमाचलमिव अपरं पश्यतां तत्र देवानां तेजः पुञ्जं समुद्भवा बभूव अतिवरा नारी सुन्दरी विस्मयप्रदा त्रिगुणा सा महालक्ष्मीः सर्वदेवशरीरजा अष्टादशभुजा रम्या त्रिवर्णा विश्वमोहिनी श्वेत आनना कृष्णनेत्रा संरक्त अधरपल्लवा ताम्रपाणि तलाकान्ता दिव्यभूषणभूषिता अष्टादशभुजा देवी सहस्रभुजमण्डिता सम्भूता असुरनाशाय तेजो राशि समुद्भवा जनमेजय उवाच कृष्णदेव महाभाग सर्वज्ञ मुनिसत्तम विस्तरं ब्रूहि तस्याः त्वं शरीरस्य समुद्भवं एकीभूतं च सर्वेषां तेजः किं वा पृथक् स्थितम् अङ्गानि चैव तस्याः तु सर्वतेजोमयानि वा भिन्नभागविभागेन जातानि अङ्गानि यानि तु मुखनास अक्षिभेदेन सर्वत्र एकभवानि च ब्रूहि तद्विस्तरं व्यास शरीर अङ्गसमुद्भवं बभूव यस्य देवस्य तेजो अंशः अङ्गं यद् अद्भुतम् आयुध आभरणादीनि दत्तानि यैः यथा यथा तत्सर्वं श्रोतुकामो अस्मि त्वन्मुखाम्बुज निर्गतं न हि तस्यापि अहं ब्रह्मन् न हि तृप्यामि अहं ब्रह्मन् सुधामया रसं पिबन् चरितं च महालक्ष्म्याः त्वन्मुखाम्बोज निःसृतं सूत उवाच इति तस्य वचः श्रुत्वा राज्ञः सत्यवती सुतः उवाच मधुरं वाक्यं प्रीणयन्निव भूपतिं व्यास उवाच शृणु राजन् महाभाग विस्तरेण ब्रवीमिते यथामति कुरुश्रेष्ठ तस्याः देहसमुद्भवं न ब्रह्मा न हरिः साक्षात् न रुद्रः न च वासवः यथा तथ्येन तद्रूपं वक्तुम् ईशः कदाचन कथं न जानामि अहं देव्याः यद्रूपं यादृशं यतः वाचारम्भणमात्रं तद् उत्पन्ना इति ब्रवीमि यत् सा नित्या सर्वदा एव आस्ते देवकार्यार्थसिद्धये नानारूपा तु एकरूपा जायते कार्यगौरवात् यथा नटः रङ्गगतः नानारूपः भवति असौ एकरूपस्वभावः अपि लोकरञ्जनहेतवे तथा एषा देवकार्यार्थम् अरूपा अपि स्वलीलया करोति बहुरूपाणि निर्गुणा सगुणानि च कार्यकर्म अनुसारेण नामानि प्रभवन्ति दात्वर्थगुणयुक्तानि गौणानि सुबहूनि अपि तद्वै बुद्धि अनुसारेण प्रब्रवीमि नराधिप यदा तेजसमुद्भूतां रूपं तस्याः मनोहरं शङ्करस्य च यत्तेजः तेन तन्मुखपङ्कजं श्वेतवर्णं शुभाकारमजायत महत्तरं केशाः तस्याः तथा स्निग्धाः याम्येन तेजसा भवन अग्राः च अतिदीर्घा वै मेघवर्णां मनोहराः नयनत्रितयं तस्याः जज्ञे पावकतेजसा कृष्णं रक्तं तदा श्वेतं वर्णत्रयविभूषितं वक्रे स्निग्धे कृष्णवर्णे सन्ध्ययोः तेजसा भ्रुवौ जाते देव्याः सुतेजस्के कामस्य धनुषी इव ते वायोः च तेजसा शस्तौ श्रवणौ सम्बभूवतुः न अतिदीर्घौ न अतिह्रस्वौ दौळौ इव मनोभुवः तिलपुष्पसमाकाराः नासिकासु मनोहराः सञ्जाता स्निग्धवर्णा वै धनदस्य च तेजसा दन्ताः शिखरिणः श्लक्ष्णाः कुन्द अग्रसदृशाः समाः सञ्जाताः सुप्रभाः राजन् प्राजापत्येन तेजसा अधरश्च अतिरक्तः अस्याः सञ्जातः अरुणतेजसा उत्तरोष्ठः तदा रम्यः कार्तिकेयस्य तेजसा अष्टादश शुभाकाराः बाहवः विष्णुतेजसा वसूनां तेजसा अङ्गुल्यः रक्तवर्णाः तथा अभवन् सौम्येन तेजसा जातं स्तनयोः युग्मम् उत्तमम् ऐन्द्रेण आस्याः तथा मध्यं जातं त्रिबलिसंयुतं जङ्गा ऊरु वरुणस्य अथ तेजसा सम्बभूवतुः नितम्बः स तु सञ्जातः विपुलतेजसा भुवः नवं नारी शुभाकारा सुरूपा सुस्वराभृशं समुत्पन्ना तथा राजन् तेजो राशि समुद्भवा तां दृष्ट्वा सुष्ठु सर्वाङ्गी सुदतीं चारुलोचनां मृदुं प्रापुः सुराः सर्वे महिषेण प्रपीडिताः विष्णुस्तु आह सुरान् सर्वान् भूषणानि आयुधानि च प्रयच्छन्तु शुभानि
अस्यै देवाः सर्वाणि साम्प्रतं स्व आयुधेभ्यः समुत्पाद्य तेजो युक्तानि सत्वराः समर्पयन्तु सर्वे अद्य देव्यै नानायुधानि वै इति श्रीमद्देवी भागवते महापुराणे अष्टादशसहस्र्यां संहितायां पञ्चमस्कन्धे देव्याः स्वरूप उद्भव वर्णनं नाम अष्टमोऽध्यायः। श्रीजगदम्बार्पणमस्तु। अथ नवमोऽध्यायः। व्यास उवाच देवा विष्णुवचः श्रुत्वा सर्वे प्रमुदिताः तदा ददुश्च भूषणानि आशु वस्त्राणि स्व आयुधानि च क्षीरोदश्च अम्बरे दिव्ये रक्ते सूक्ष्मे तथा अजरे निर्मलं च तथाहारं प्रीतः तस्मै सुमण्डितं ददौ चूडामणिं दिव्यं सूर्यकोटिसमप्रभं कुण्डले च तथा शुभ्रे कटकानि भुजेषु वै केयूरान् कङ्कणान् दिव्या नानारत्नविराजितान् ददौ तस्य विश्वकर्मा प्रसन्न इन्द्रियमानसः नूपुरौ सुस्वरौ कान्तौ निर्मलौ रत्नभूषितौ ददौ सूर्यप्रतीकाशौ त्वष्टा तस्यै सुपादयोः तथा ग्रैवेयकं रम्यं ददौ तस्यै महार्णवः अङ्गुलीयकरत्नानि तेजोवन्ती च सर्वशः अम्लानपङ्कजां मालां गन्धाढ्यां भ्रमर अनुगां तथैव वैजयन्तीं च वरुणः संप्रयच्छत हित्वा हिमवान् अथ सन्तुष्टः रत्नानि विविधानि च ददौ च वाहनं सिंहं कनक आभं मनोहरं भूषणैः भूषिता दिव्यैः सा रराज वराशुभा सिंहारूढा वरारोह सर्वलक्षकसंयुता विष्णुचक्रात् समुत्पाद्य ददौ अस्यै रथाङ्गकं सहस्रारं स दीप्तं च देवारी शिरसं हरम् त्रिशूलात् समुत्पाद्य शङ्करः शूलमुत्तमं ददौ देव्यै सुरारीणां कृन्तनं भयनाशनं वरुणश्च प्रसन्नात्मा ददौ शङ्खं समुज्ज्वलं घोषवन्तं स्वशङ्कात् तु समुत्पाद्य सुमङ्गलं हुताशनः तथा शक्तिं शातग्नीं सुमनोजवां प्रायच्छत्तु प्रसन्नात्मा तस्यै दैत्य विनाशिनीं इषुधिं बाणपूर्णं च चापं च अद्भुतदर्शनं मारुतः दत्तवान् तस्यै दुराकर्षं करस्वरं स्ववज्रात् वज्रम् उद्यम्य ददौ इन्द्रः अतिदारुणं घण्टाम् ऐरावतात् तूर्णं शुशब्दं च अतिसुन्दरां ददौ दण्डं यमः कामं कालदण्डसमुद्भवं येन अन्तं सर्वभूतानाम् अकरोत् काल आगते ब्रह्मा कमण्डलुं दिव्यं गङ्गावारी प्रपूरितं ददौ अस्यै मुदा युक्तः वरुणः पाशमेव च कालखड्गं तथा चर्म प्रायच्छत्तु नराधिप परशुं विश्वकर्मा च तीक्ष्णमस्यै ददौ अथ धनदस्तु सुरापूर्णं पानपात्रं सुवर्णजं पङ्कजं वरुणश्च अदात् देव्यै दिव्यं मनोहरं गदां कौमोदकीं त्वष्टा घण्टा शतनिनादिनीम् अदात् तस्यै प्रसन्नात्मा सुरशत्रुविनाशिनीम् अस्त्राणि अनेकरूपाणि तदा अभेदं च दंशनं ददौ त्वष्टा जगन्मात्रे निजरश्मीन् दिवाकरः स आयुधां भूषणैः युक्तां दृष्ट्वा ते विस्मयं गताः तुष्टुवुः तां सुराः देवीं त्रैलोक्यमोहिनीं शिवां देवावूचुः नमः शिवायै कल्याण्यै शान्त्यै पुष्ट्यै नमो नमः भगवत्यै नमो देव्यै रुद्राण्यै सततं नमः कालरात्र्यै तथा अम्बायै इन्द्राण्यै ते नमो नमः सिद्ध्यै बुद्ध्यै तथा वृद्ध्यै वैष्णव्यै ते नमो नमः पृथिव्यां या स्थिता पृथिव्या न ज्ञाता पृथिवीं च या अन्तस्थिता यमयति वन्दे ताम् ईश्वरीं परा मायायां या स्थिता ज्ञाता मायया न च ताम् अजाम् अन्तस्थिता प्रेरयत्रीं नमः शिवां कल्याणं कुरु भोः मातः त्राहि नः शत्रुतापितान् जहि पापं हयारिं त्वं तेजसा स्वेन मोहितं कलं मायाविनं घोरं श्रीवद्यं वरदर्पितं दुःखदं सर्वदेवानां नानारूपधरं शठं त्वमेका सर्वदेवानां शरणं भक्तवत्सले पीडितान् दानवेन अद्य त्राहि देवी नमोऽस्तु ते। व्यास उवाच एवं स्तुता तदा देवी सुरैः सर्वसुखप्रदा तानुवाच महादेवी स्मितपूर्वं शुभं वचः देवी उवाच भयं त्यजन्तु गीर्वाणाः महिषात् मन्दचेतसः हनिष्यामि रणे अद्य एव वरदृप्तं विमोहितम् व्यास उवाच इत्युक्त्वा सा सुरान् देवी जहास अतीव सुस्वरं चित्रं एतच्च संसारे ब्रह्म मोहयुतं जगत् ब्रह्म विष्णु महेशाद्याः
स इन्द्राश्च अन्ये सुराः तथा कम्पयुक्ताः भयत्रस्ताः वर्तन्ते महिषात् किल अहो दैवबलं घोरं दुर्जयं सुरसत्तमाः कालः कर्ता अस्ति दुःखानां सुखानां प्रभुः ईश्वरः सृष्टिपालनसंहारे समर्था अपि ते यदा मुह्यन्ति क्लेशसन्तप्ताः महिषेण प्रपीडिताः इति कृत्वा स्मितं देवी स अट्टहासं चकारः उच्चैः शब्दं महाघोरं दानवानां भयप्रदं च कम्पे वसुधा तत्र श्रुत्वा तच्छब्दमद्भुतं चेलुश्च पर्वताः सर्वे चुक्षोभ अब्धिश्च वीर्यवान् मेरुश्च छालशब्देन दिशः सर्वाः प्रपूरिताः भयं जग्मुः तदा श्रुत्वा दानवाः तत्स्वनं महत् जय पाहीति देवाः तामूचुः परमहर्षिताः महिषः अपि स्वनं श्रुत्वा चुकोप मदगर्वितः किम् एतद् इति तान् दैत्यान् पप्रच्छ स्वनशङ्कितः गच्छन्तु त्वरिताः दूताः ज्ञातुं शब्दसमुद्भवं कृतः केन अयम् अत्युग्रः शब्दः कर्णव्यताकरः देवः वा दानवः वापि यो भवेत् स्वनकारकः गृहीत्वा तं दुरात्मानं मत्समीपं नयन्तु इह कनिष्यामि दुराचारं गर्जन्तं स्मया दुर्मदं क्षीण आयुष्यं मन्दमतिं नयामि यमसाधनं पराजिताः सुराः कामं न गर्जन्ति भयातुराः न असुराः मम वश्याः ते कस्य इदं मूढचेष्टितं त्वरिता माम् उपायान्तु ज्ञात्वा शब्दस्य कारणम् अहं गत्वा हनिष्यामि तं पापं विततश्रमं व्यासोवाच इत्युक्ताः तेन ते दूताः देवीं सर्वाङ्गसुन्दरीम् अष्टादशभुजां दिव्यां सर्वाभरणभूषितां सर्वलक्षणसम्पन्नां वर आयुधधरां शुभां ददतीं चषकमहस्ते पिबन्तीं च मुहुः मधु संवीच्य भयभीताः ते जग्मुः त्रस्ताः सुशङ्किताः सकाशे महिषस्य आशुतमूचुः स्वरकारणं दूता ऊचुः देवी दैतेश्वर प्रौढा दृश्यते काचित् अङ्गना सर्वाङ्गभूषणा नारी सर्वरत्न उपशोभिता न मानुषी न आसुरी दिव्या रूपा मनोहरा सिंहारूढ़ा युधधरा सिंहारूढ़ आयुधधरा च अष्टादशकरा सा नादं कुरुते नारी लक्ष्यते मदगर्विता सुरापानरता कामं जानीमः न स भर्तृका अन्तरिक्षस्थिता देवाः तां स्तुवन्ति मुदान्विताः जयति पाहीति नः च इति जहि शत्रुम् इति प्रभो न जाने का वरारोह कस्य वा सा परिग्रहः किमर्थम् आगता यश अत्र किं चिकीर्षति सुन्दरी द्रष्टुं नैव समर्थाः स्मः तत्तेजः परिदर्शिताः शृङ्गारवीरहासाढ्या रौद्रा अद्भुतरसान्विता दृष्ट्वा एवं विधां नारीम् असम्भाष्य समागताः वयं त्वद् आज्ञया राजन् किं कर्तव्यम् अतः परम् महिष उवाच गच्छ वीर मया आदिष्टः मन्त्रिश्रेष्ठ बलान्वितः समाधिभिः उपायैः त्वं सम् आनय शुभ आननां न आयाति यदि सा नारी त्रिभिः सामादिभिः तु इह अहत्वा तां वरारोहां त्वम् आनय मम अन्तिकं करोमि पट्टमहिषीं तां मराळभ्रुवं मुदा प्रीतियुक्ता सम् आयाति यदि सा मृगलोचना रसभङ्गः यथा न स्यात् तथा कुरु मम ईप्सितं श्रवणात् मोहितः अपि असि अयम् अद्य तस्याः रूपस्य श्रवणात् मोहितः अस्मि अद्य तस्याः रूपस्य सम्पदा व्यास उवाच महिषस्य वचः श्रुत्वा पेशलं मन्त्रिसत्तमः जगाम तरसा कामं गज अश्व रथसंयुतः गत्वा दूरतरं स्थित्वा तामुवाच मनस्विनीं विनय अवनतः श्लक्ष्णं मन्त्री मधुरया गिरा प्रधान उवाच का असि त्वं मधुरालापे किम् अत्र आगमनं कृतं पृच्छति त्वां महाभागे मन्मुखेन मम प्रभुः स जेताः सर्वदेवानाम् अवध्यस्तु नरैः किल ब्रह्मणः वरदानेन गर्वितः चारुलोचने दैत्येश्वरः असौ बलवान् कामरूपधरः सदा श्रुत्वा तां सम् उपायातं चारुवेषाम् मनोहरां द्रष्टुम् इच्छति राजा मे महिषः नाम पार्थिवः मानुषं रूपमादाय त्वत्समीपं समेष्यति यथा रुच्येत सा चारु अङ्गी तथा मन्यामहे वयं तर्हि ये हि मृगश्रावाक्षी समीपं तस्य धीमतः नो चेत् इह आनयामि येनं राजानं भक्तितत्परं तथा करोमि देवेशि यथा ते मनसा ईप्सितं वशगः असौ तव अत्यर्थं रूपसंश्रवणात् तव करबोरु वद आशु त्वं
संविधेयं मया तथा इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां पञ्चमस्कन्धे महिषमन्त्रिणा देवी वार्ता वर्णनं नाम नवमोऽध्यायः। सर्वं जगदम्बार्पणमस्तु। अथ दशमोऽध्यायः। व्यास उवाच इति तस्य वचः श्रुत्वा प्रहस्य प्रमदोत्तमा तमुवाच महाराज मेघगम्भीरया गिरा। देवी उवाच मन्त्रिवर्य सुराणां वै जननीं विद्धि मां किल महालक्ष्मी इति ख्यातां सर्वदैत्यनिषूदिनीं प्रार्थिता अहं सुरैः सर्वैः महिषस्य वधाय च पीडितैः दानवेन्द्रेण यज्ञभागबहिष्कृतैः तस्मादिह आगता अस्मि अद्य तद्वदार्थं कृत उद्यमा एकाकिनीन सैन्येन संयुता मन्त्रिसत्तमा यत् त्वया अहं सामपूर्वं कृत्वा स्वागतम् आदरात् उक्ता मधुरया वाचा तेन तुष्टा अस्मि ते अनग नो चेत् हन्मि दृशा त्वां वै कालाग्निसमया किल कस्य प्रीतिकरं न स्यात् माधुर्यवचनं खलु गच्छ तं महिषं पापं वद मद्वचनातीदं गच्छ पातालम् अधुना जीवित इच्छा यद् अस्ति ते नो चेत् कृत आगसां दुष्टं हनिष्यामि रणाङ्गणे मद्बाणचूर्णदेहः त्वं गन्तासि यमसाधनं दयाळुत्वं मम इदं त्वं विदित्वा गच्छ सत्वरं हते त्वयि सुराः मूढ स्वर्गं प्राप्स्यसि सत्वरम् तस्मात् गच्छस्व त्यक्त्वा एकः मेदिनीं च स सागरां पातालं तरसामन्द यावत् बाणाः न मे अपतन् युद्ध इच्छा चेत् मनसि ते तर्हि ये हि त्वरितः असुर वीरैः महाबलैः सर्वैः नयामि यमसाधनं युगे युगे महामूढ हताः त्वत्सदृशाः किल असङ्ख्याताः तथा त्वां वै हनिष्यामि रणाङ्गणे साफल्यं कुरु शस्त्राणां धारणे तु श्रमो अन्यथा तद्युध्यस्व मया सार्धं समरे समरपीडित मा गर्वं कुरु दुष्टात्मन् यन्मे अस्ति ब्रह्मणः वरः स्त्रीवद्यत्वे त्वया मूढा पीडिताः सुरसत्तमाः कर्तव्यं वचनं दातुः तेन अहं त्वाम् उपागता स्त्रीरूपम् अतुलं कृत्वा सत्यं हन्तुं कृत आगसां यथा इच्छं गच्छ वा मूढ पातालं पन्नग आवृतं हित्वा भूसुर सद्मा अद्य जीवित इच्छा यद् अस्ति ते व्यासोवाच इत्युक्तः स ततो देव्या मन्त्रीश्रेष्ठः बलान्वितः प्रत्युवाच निशम्य असौ वचनं हेतुगर्भितं देवी स्त्री सदृशं वाक्यं ब्रूषे त्वं मदगर्विता क्व असौ क्व त्वं कथं युद्धम् असम्भाव्यम् इदं किल एकाकिनी पुनर्बाला प्रारब्ध यौवना मृदु महिषः असौ महाकायः दुर्विभाव्यं हि सङ्गतं सैन्यं बहुविधं तस्य हस्ति अश्वरथसङ्कुलं पदादिगणसंविद्धं नाना आयुधविराजितं कः क्रमः करिराजस्य मालती पुष्पमर्दने मारणे तव वामोरो महिषस्य तथारणे यदि त्वां परुषं वाक्यं ब्रवीमि स्वल्पम् अपि अहं शृङ्गारे तद्विरुद्धं हि रसभङ्गात् बिभेमि अहं राजा अस्माकं सुररिपुः वर्तते त्वयि भक्तिमान् साममेव मया वाच्यं दानयुक्तं तथावचः नो चेत् हन्मि अहम् अद्य एव बाणेन त्वां मृषा वदां मिथ्या अभिमानचतुरां रूपयौवनगर्वितां स्वामी मे मोहितः श्रुत्वा रूपं ते भुवन अतिगं तत्प्रियार्थं प्रियं कामं वक्तव्यं त्वयि यन्मया राज्यं तव धनं सर्वं दासः ते महिषः किल कुरु भावं विशालाक्षि त्यक्त्वा रोषं मृतिप्रदं पदामि पादयोः ते अहं भक्तिभावेन भामिनी पट्टराज्ञी महाराज्ञः भव शीघ्रं शुचिस्मिते त्रैलोक्यविभवं सर्वं प्राप्स्यसि त्वम् अनाविलं सुखं संसारजं सर्वं महिषस्य परिग्रहात् देवी उवाच शृणु सचिव वक्ष्यामि वाक्यानां सारमुत्तमं शास्त्रं दृष्टेन मार्गेण चातुर्यम् अनुचिन्त्य च महिषस्य प्रधानः त्वं मया ज्ञातं धिया किल पशुबुद्धिस्वभावः असि वचनात् तव साम्प्रतं मन्त्रिणः त्वादृशाः यस्य स कथं बुद्धिमान् भवेत् उभयोः सदृशोः योगः कृतो अयं विधिना किल यदुक्तं स्त्रीस्वभाव असि तद्विचारय मूढकिं पुमान् न अहं तत्स्वभाव अभवं स्त्रीवेषधारिणी याचितं मरणं पूर्वं स्त्रिया त्वत्प्रभुणा यथा तस्मात् मन्ये अतिमूर्खो असौ न वीररसवित्तमः कामिन्यामरणं क्लीबः रथिदं शूरदुःखदं प्रार्थितं प्रभुणा तेन महिषेण आत्मबुद्धिना तस्मात् स्त्रीरूपमादाय कार्यं
कर्तुम् उपागता कथं बिभेमि तद्वाक्यैः धर्मशास्त्रविरोधकैः विपरीतं यदा दैवं तृणं वज्रसमं भवेत् विदिश्चेत् सुमुखः कामं कुलिशं तूलवत्तदा किं सैन्यैः आयुधैः किं वा प्रपञ्चैः दुर्गसेवनैः मरणं साम्प्रतं यस्य तस्य सैन्यस्तु किं फलं यदा अयं देहसम्बन्धः जीवस्य कालयोगतः तदेव लिखितं सर्वं सुखं दुःखं तथा मृतिः यस्य येन प्रकारेण मरणं दैवनिर्मितं तस्य तेन एव जायेत न अन्यथा इति निश्चयः ब्रह्मादीनां यथा काले नाश उत्पत्ति विनिर्मिते तथा एव भवतः कामं किम् अन्येषां विचार्यते ये मृत्युधर्मिणः तेषां वरदानेन दर्पिताः मरिष्यामः न मन्यन्ते ते मूढाः मन्दचेतसः तस्मात् गच्छ नृपं ब्रूहि वचनं मम सत्वरं यदा आज्ञापयते भूपः तत्कर्तव्यं त्वया किल मघवा स्वर्गमाप्नोतु देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत अन्यथा चेत् मतिः मन्द महिषस्य दुरात्मनः तद्युद्धस्व मया सार्धं मरणाय कृत आदरः मन्यसे सङ्गरे भग्ना देवाः विष्णुपुरोगमाः दैवं हि कारणं तत्र वरदानं प्रजापतेः व्यास उवाच इति देव्याः वच श्रुत्वा चिन्तयामास दानवः किं कर्तव्यं मया युद्धं गन्तव्यं वा नृपं प्रति विवाहार्थम् इह आज्ञप्तः राज्ञा कामातुरेण वै तत्कथं वीरसं कृत्वा गच्छेयं नृपसन्निधौ इयं बुद्धिः समीचीना यद्व्रजामि कलिं विना यथा आगतं तदा शीघ्रं राज्ञे संवेदयामि अहं स प्रमाणं पुनः कार्ये राजा मतिमतांबरः करिष्यति विचार्य एव सचिवैः निपुणैः सह सहसा न मया युद्धं कर्तव्यम् अनया सह जये पराजये वापि भूपतेः अप्रियं भवेत् यदि मां सुन्दरी हन्यात् अहं वा हन्मि तां पुनः येन केनापि उपायेन स कुप्येत पार्थिवः किल तस्मात् तत्रैव गत्वा अहं बोधयिष्यामि तं नृपं यथा अद्य अभिहितं देव्या यथा रुचि करोतु सः व्यास उवाच इति संचिन्त्य मेधावी जगाम नृपसन्निधौ प्रणम्य तम् उवाच इदं कृताञ्जलिः अमात्यकः मन्त्री उवाच राजन् देवी वरारोहा सिंहस्य उपरि संस्थिता अष्टादशभुजा रम्या वरायुधधरा परा सा मया उक्ता महाराज महिषं भजभामिनी महिषी भव राज्ञः त्वं त्रैलोक्य अधिपतेः प्रिया पट्टराज्ञी त्वमेव अस्य भविता न अत्र संशयः स तव आज्ञाकरः जातः वशवर्ती भविष्यति त्रैलोक्य विभवं भुक्त्वा चिरकालं वरानने महिषं पतिम् आसाद्य योषितां सुभगा भव इति मद्वचनं श्रुत्वा सा स्मय आवेश मोहिता मामुवाच विशालाक्ष्मी स्मितपूर्वम् इदं वचः माहिषी गर्भसम्भूतं पशूनाम् अधमं किल बलिं दास्यामि अहं देव्यै सुराणां हितकाम्यया कां मूढा कामिनी लोके महिषं वै पतिं भजेत् मादृशी मन्दबुद्धे किं पशुभावं भजेतिह माहिषी महिषं नाथं शृङ्गसंयुतं कुरुते क्रन्दमाना वै न अहं तत्सदृशी शठा करिष्ये अहं हृदे युद्धं हनिष्ये त्वां सुर अप्रियं गच्छ वा दुष्ट पातालं जीवित इच्छा यद् अस्ति ते परुषं तु तया वाक्यम् इत्युक्तं नृपमत्तया तच्छ्रुत्वा अहं सम आयातः प्रविचिन्त्य पुनः पुनः रसभङ्गं विचिन्त्य एव न युद्धं तु मया कृतम् आज्ञां विना तव आयान्तं कथं कुर्यां वत उद्यमं सा अतीव च बलोन्मत्ता वर्तते भूपभामिनी भवितव्यं न जानामि किं वा भावी भविष्यति कार्ये अस्मिन् त्वं प्रमाणं नः मन्त्रः अतीव दुरासदः युद्धं पलायनं श्रेयः न जाने अहं विनिश्चयम् इति श्रीमद्देवी भागवते महापुराणे अष्टादशसाहस्रयां संहितायां पञ्चमस्कन्धे मन्त्रीद्वार महिषासुरेण देव्या सह विवाहप्रस्तावः नाम 10मोऽध्यायः। सर्वं जगदम्बार्पणमस्तु।